श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयसकरामुखो तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते येन स नित्यसंन्यासी यो न काङ्क्षति निर्द्वन्द्वो हि कामभावो सुखं बन्धाय सांख्ययोगो प्रथक्वालाः प्रवदन्ति न पण्डिताः एकमाप्याश्रितः सम्यक् उभयोर्विन्दते फलम् यत्साङ्ख्ये प्राप्यते स्थानम् तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति हरि ओम् हरि ओम् हरि ओम् धन्यवाद। Just want to attempt to introduce the terrain we have inside us. Then the people will